ஸ்ரீமன் நாராயணியம் தஷகம் பத்து சிருஷ்டி பேதாக படைப்பின் வகைகள் படைப்புகளின் வர்ணனை கோபிகா ஜீவனஸ்மரணம் கோவிந்த கோவிந்தா வைகுண்ட सादात् अम्बोजयोनिरसृजत् किल जीवदेहान् स्थाश्रूणि बोरुकमयानि ततातिरश्चाम् जातिम् मनुष्यणिवकानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति उद्दामतामसपदार्थविदानदूनः तेने त्वदीयचरणस्मरणं विशुद्ध्यै तावत् ससर्जमनसा सनकं सनन्दं भूयः मुनिंच सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमाणाः त्वत्पादभक् रसिका जगृहूर्नवाणी तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य ब्रूमद्यतो जनिमृडो भवदेकदेशख नामानि मे कुरुपदानि च हाविरिञ्चेति विरिञ्चेति आदौ रुरोद किल तेन स एकादशाह्वयतया च विभिन्नरूपं रुद्रं विदाय दयिता श दत्त्वा तावन्त्य दत्त च पदानि भवत्प्रणुन्नः प्राहः प्रजा विरचनाय च सादरं तम् रुद्राभिसृष्टभयदाकृतिरुद्रसङ्गमाणभुवनत्रयभीतचेताः मामा प्रजा सृज तपश्चरमङ्गलायेति आचष्ट तं कमलभूर्भवदीरितात्मा तस्यात सर्गरसिकस्य मरीचिरत्रिः तत्रा गिराक्रतुमुनेः पुलकः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन्भवदङ्ग्रिदासः धर्मादिकान् अभिसृजन्नत कर्दमं च वाणीं विधाय बिधिरङ्गज सङ्कुलोऽभूध त्वद्बोधितैः सनकदक्ष उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिबहानपि सर्वविद्याः कुर्वन् निजाननगणा चतुरानोऽसौ पुत्रेषु तेषु विनिधाय स सर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमतदेहमजो विभज्य स्त्रीपुंस भावमभजन्मनुतद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयस्त्वं गोविन्दमारुतपुरेश निरुन्धिरोगान् श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्दा गो